एकनिमिषम् आम् सर एकनिमिषम् आम् यस यस सर्वेभ्यः नमः। प्रथमाध्याये द्वितीयाह्निकम् अधुना आरभ्यते। कारणभावात् कार्याभावः इत्यारब्धम्। वस्तुतस्तु शास्त्राणि किमर्थं प्रवर्तन्ते इति चेत् कार्याणि दृश्यन्ते, तत् कारणानि न दृश्यन्ते। क्वचित् दृश्यन्ते क्वचित् न दृश्यन्ते। कार्यं तावत् अनुभवसिद्धम्, तत् कारणजिज्ञासा तावत् सहजा भवति। इदमत्र कार्यं किमत्र कारणम्? उदाहरणं तत्र प्रातः सूर्यप्रकाशः सर्वत्र प्रसृतः भवति। प्रातः सूर्यः उदेति सायमस्तमेति, किमत्र कारणम्? कथमिदं भवति? केन निमित्तेन सूर्यः प्राच्यां दिशि उदयाचले सूर्यः दृश्यते, केन वा निमित्तेन सायमस्तं गतः भविष्यति सागरतीरे इत्येवं रूपेण जिज्ञासा भवति। तत्र कथं जिज्ञासा एका, केन निमित्तेन इति जिज्ञासा अपरा, किमर्थमिदम् इति प्रयोजनजिज्ञासा अपरा। एवञ्च सामान्यतः जिज्ञासा त्रयं भवति। कथम् इयं जायते, केन निमित्तेन इदं जायते, किमर्थं, किं प्रयोजनमस्य। एवं प्रयोजनं किमिति जिज्ञासा प्रयोजनजिज्ञासा। कथमिति जिज्ञासा इति कर्तव्यता जिज्ञासा। केन निमित्तेन जिज्ञासा इति कारणजिज्ञासा, हेतुजिज्ञासा। अत्र शास्त्राणि यानि प्रवर्तन्ते, कार्यमूलं प्रपञ्चं दृष्ट्वा यादृश जिज्ञासा सर्वैः अनुभूयते, तादृश जिज्ञासायाः तत्र कार्यदृष्टौ कारणानुमितिः इति सहजा। एवञ्च सर्वाणि शास्त्राणि कारणजिज्ञासापराण्येव भवन्ति। पश्यन्तु, अत एव कारणं यद्वा कारणलक्षणायैव कारणलक्षणकरणार्थमेव शास्त्राणि प्रवृत्तानि दृश्यन्ते। किमर्थं कारणानि लक्ष्यन्ते, किमर्थं कारणानि निरूप्यन्ते इति चेत्, यदि कारणं ज्ञातं भवति, साधनं ज्ञातं भवति, तर्हि साधने प्रयासं कुर्वाणः, साधने प्रवृत्तिं कुर्वाणः जनः साध्यं प्राप्नोति। कारणे प्रवृत्तिं कुर्वाणः जनः यतः कारणं तस् कारणे स्वतन्त्रः भवति, यः कारणे स्वतन्त्रः सः कार्ये स्वतन्त्रः। एतत् पश्यन्तु, एतत् भवन्तः लिखित्वा स्थापयन्तु। यः कारणे स्वतन्त्रः सः कार्ये स्वतन्त्रः। एवञ्च कारणम् अधीनं भवति चेत् कारणं प्रयोज्य कार्याणि सम्पादयितुं शक्यन्ते। सुखस्य हेतुः कः इति ज्ञाते सुखं प्राप्तुं शक्यते। किमर्थं? सुखस्य हेतुः कः इति तत्त्वज्ञानेन सुखसाधनेषु स्वातन्त्र्यं यः प्राप्नोति, सुखसाधनानि उपयुज्य प्रयोज्य सः सुखमेव प्राप्तुं शक्नोति। एवञ्च सुखप्राप्तौ हेतुज्ञानम् अपेक्षितं भवति।
एवमेव लोके यानि कार्याणि दृश्यन्ते तेषु कार्येषु स्वातन्त्र्यम् अपेक्षितं चेत् कार्येषु यदि अधिकारः अपेक्षितः कारणे कारणवशत्वम् अपेक्षितं कारणानां कारणानि यस्य वशे भवन्ति तस्य वशे कार्याणि भवन्ति अतएव कार्याणि वशीकर्तुं प्रयासः न करणीयः कारणानि वशीकर्तुं प्रयासः करणीयः सर्वाणि शास्त्राणि अतएव कारणतत्त्वज्ञानपराणि दुःखं चेत् दुःखस्य कारणं किं दुःखकारणानि ज्ञात्वा तत्परिहृत्य दुःखं निवारयेत् सुखं कार्यं चेत् सुखस्य कारणं किं दुःख सुखकारणानि संस्थाप्य तद्वारा सुखं प्राप्नुयात् सृष्टेर्मूलं किं सृष्टेर्मूलं ज्ञात्वा मूलस्य प्रयोगेण सृष्टौ स्वाभिमतसृष्टौ अधिकारः प्राप्तव्यः इत्येवं क्रमेण सर्वत्रापि कारणजिज्ञासा क्रियते अतएव कार्यकारणस्वरूपं यावत्पर्यन्तं न ज्ञायते कार्यकारणस्वरूपविषये महान् विमर्शः प्रवृत्तः शास्त्रेषु कार्यं कारणमित्येव नास्ति इति केचन कार्यं कारणमिति किमपि नास्ति इति केचन कार्यमपि अस्ति कारणमपि अस्ति पृथङ् नास्ति इत्यपरे कार्यकारणयोः सतोरपि तत्र कार्यकारणयोः द्वयोः सतोरपि कारणाधीनं कार्यमिति वक्तुं न शक्यते इति अन्ये केचन कारणाधीनं कार्यमिति नास्ति अपि तु कारणं पृथक् कार्यं पृथक् तावदेव कारणं कार्यमिति दृश्यते कारणाधीनं कार्यमिति किमपि नास्ति इति केचित् एवं नानामतेषु सत्सु अस्माभिः निर्णयः करणीयो भवति कार्यस्य स्वरूपं किं कारणस्य स्वरूपं किं तयोः कीदृशः सम्बन्धः एवञ्च कार्यं कारणमिति उपाधिद्वयस्य स्वरूपस्य उपाधिद्वयस्य तत्स्वरूपस्य च तल्लक्षणस्य च ज्ञानं कार्यकारणभाव सम्बन्धज्ञानम् इति बृहत् उदाहरणं पश्यन्तु उदाहरणरूपेण वयं पश्यामः बौद्धमते सर्वं क्षणिकं किमपि कस्यापि कारणं नास्ति यद्यपि कारणकार्यपरम्परायां दृश्यते किञ्चित् कार्यमिति तत्पूर्वतनं किञ्चित् कारणमिति परन्तु तत्र पूर्वोत्तरभाव एव अस्ति पूर्वोत्तरभावमात्रेण कयोश्चित् पदार्थयोर्मध्ये कार्यकारणभावः इति सम्बन्धः कल्पयितुं नैव शक्यः द्वयोरपि क्षणिकत्वात् कार्यं कारणमिति किमपि नास्ति सर्वं क्षणेन उत्पद्यते नश्यति च तस्मात् कार्यकारणभाव व्यवस्थामेव तिरस्कुर्वाणाः बौद्धादयः अपरत्र कार्यं कारणं च स्वीकृतं सांख्यैः परन्तु कार्यं कारणमित्येकमेव न पृथक् द्वयं कारणमेव कार्यरूपेण परिणमते कार्यं कारणमेव इति कार्यातिरिक्तं किञ्चित् कारणं कारणातिरिक्तं किञ्चित् कार्यम् इति नास्ति इति कथयन्तः सांख्यादयः कार्यं कारणं चेति भिन्नमेव किञ्चित् कारणात् कार्यं भिन्नं किञ्चित् कारणमेव कार्यात्मना न परिणमते परिणामवादः न अङ्गीकृतः इति वैशेषिकाणाम् एवञ्च कार्यं भिन्नं कारणस्य स्वरूपं भिन्नम् एवं नानारूपेण कार्यकारणभावस्वरूपेषु विवदन्तः दार्शनिकाः दृश्यन्ते तत्र अस्माभिः कार्यस्य स्वरूपं कारणस्य स्वरूपं सम्यक् ज्ञातव्यं भवति अतः सर्वाणि शास्त्राणि कार्यकारणस्वरूपनिरूपणाय एव प्रवर्तन्ते इत्यतो हेतोः द्वितीयाह्निके पूर्वं यत् द्रव्यादीनां पदार्थानां कार्यैकत्वं स्वीकृत्य कारणैकत्वं स्वीकृत्य साधर्म्यम् इत्यादिकं प्रतिपादितं तत्र कार्यकारणभावः सर्वत्र प्राधान्येन दर्शितः तदपि दृष्टं स्यात् मध्ये साधर्मवैधर्मप्रकरणे प्रमुखं तत्र लक्षणं यद् दृश्यते अन्तर्निहितं यत् तत्त्वं दृश्यते तत् कार्यकारणभावः एव आसीत् अतएव कार्यकारणभावम् अनिरूप्य साधर्म्यं ज्ञातुं नैव शक्यते
अतएव पूर्वं द्रव्यादिपदार्थानां सम्बन्धनिरूपणावसरे साधर्मवैधर्म्यप्रकरणे यः कार्यकारणभावः प्राधान्येन तत्र प्रदर्शितः, कार्याणि दर्शितानि कारणानि इति दर्शनं तन्मुखेन साधर्म्यादिकं दर्शितं, तदर्थम् इदानीं कार्यकारणभावस्वरूपनिरूपणाय द्वितीयाह्निकं प्रवृत्तम्। तत्र प्रथमं कथयति व्यतिरेकं निरूपयति। प्रथमं किमर्थं कारणस्य कार्यस्य कारणाधीनत्वं कथं, कार्यस्य कारणाधीनत्वम् इति यत् अस्माभिः ज्ञातं सर्वत्रापि, कार्यं कारणमस्ति चेत् कार्यं, कार्यस्य कारणाधीनत्वम् एतदस्ति, तत् किमर्थम् इति चेत् तन्निरूपयितुं व्यतिरेकं दर्शयति। सर्वत्र अनुभवसिद्धं व्यतिरेकं दर्शयति। कारणाभावात् कार्याभावः लोकसिद्धः। एतदर्थं शास्त्रं कारणाभावात् कार्याभावः इत्येतत् निरूपणाय शास्त्रं न प्रवर्तते, अपि तु लोकसिद्धः नियमः अत्र प्रथमं गृहीतः, कारणाभावात् कार्याभावः। एतदर्थम् अस्माभिः शास्त्रं न पठनीयं। कारणाभावात् कार्याभावः लोकसिद्धो विषयः। यथा दण्डाभावात् घटाभावः, दीपाभावे प्रकाशाभावः, दीपाभावे प्रकाशाभावः, यथा संपर्काभावे संवादाभावः। इदानीम् आवयोर्मध्ये संवादः प्रवृत्तः। संपर्कः इति त्रुटितः, इंटरनेट संपर्कः त्रुटितश्चेत् संवादः त्रुटितः। एवञ्च संपर्काभावे संवादाभावः। एवं यथा नेत्राभावे दर्शनाभावः, नेत्राभावे दर्शनाभावः। एवञ्च कारणाभावे कार्याभावः इति सिद्धमनेन। वस्तुतस्तु एतत् प्रातिष्ठिकरूपेण अस्माकं दण्डाभावे घटाभावः दृष्टः, तन्तुभावे पटाभावो दृष्टः, एवं दीपाभावे प्रकाशाभावो दृष्टः, वागिन्द्रियाभावे जिह्वाभावे वागभावो दृष्टः, नेत्राभावे दर्शनाभावो दृष्टः। इत्येवं तत्र तत्र नाना वस्तूनाम् अभावे प्रातिष्ठिकरूपेण अन्येषां वस्तूनाम् अभावः अपि दृष्टः। परन्तु तत्र केन निमित्तेन तथा जायते इति अस्माभिः दृष्टं भवति। तत् सामान्यरूपेण यदि पश्यामः, कारणाभावात् कार्याभावः दृष्टः। बीजाभावात् अंकुराभावः इति उक्तम्। एवञ्च दण्डघटयोः बीजाङ्कुरयोः कार्यकारणभावं विना एतत् अस्माभिः वक्तुं न शक्यते। दण्डाभावे घटाभावः वक्तुं शक्यते, बीजाभावे अंकुराभावः वक्तुं शक्यते। कथमुक्तं भवद्भिः कारणाभावे कार्याभावः इति? किमर्थमिति चेत् दण्डघटयोर्मध्ये बीजाङ्कुरयोर्मध्ये कार्यकारणभावः निश्चितः। यथा च अस्माभिः दृष्टं दण्डाभावे घटाभावः, बीजाभावे अंकुराभावः, दीपाभावे प्रकाशाभावः, जलाभावे शैत्याभावः इति, तथा कारणाभाव तत् संगृह्य अस्माभिरुच्यते कारणाभावे कार्याभावः इति। अन्यथा वेमाद्यभावेपि घटाभावः, शिलाशाकाशकलाद्याभावेपि अंकुराद्यभावः स्यात्। यदि एवं नाङ्गीक्रियते किं भवति इति चेत्, कस्यचित् वस्तुनः अभावे अन्यस्य कस्यचित् वस्तुनः अभावः कथं भवद्भिः वक्तुं शक्यते? तयोर्मध्ये यदि सम्बन्धः न स्यात् तर्हि कस्यापि वस्तुनः अभावे कस्यापि वस्तुनः अभावः इति लोके सिद्धो भवेत्। तथा नास्ति लोके। अनियता व्यवस्था नास्ति एषा। अद्य अत्र नागपुरे दीपाभावे किं देहल्यां प्रकाशाभावो भवति? यथा अधुना सूर्याभावे अत्र भारतदेशे सूर्यप्रकाशाभावे अमेरिकायां किं दिवाभावः भवति? नास्ति। एवञ्च यत्र कारणाभावः तत्रैव कार्य, यत्र वस्तुनः अभावः तत्रैव तद्वस्तु अन्यस्य वस्तुनः अभावः नियततया दृश्यते।
तर्हि स नियमः कथं जातः इति वक्तव्यं। तत् सम्बन्धं विना तादृशनियमः अनुपत्तिः। अतएव सम्बन्धः कीदृशः सः इत्युक्ते तस्य सम्बन्धस्यैव नाम कार्यकारणभावः इति। ययोर्मध्ये कार्यकारणो भावो भवति तत्र कारणाभावे कार्याभावः लोके दृश्यते। अतएव दण्डाभावे घटाभावः, बीजाभावे अंकुराभावः। एवञ्च दण्डघटयोरभावे बीजाङ्कुरयोरभावः यः लोके अनुभवसिद्धः सः प्रातिस्विक व्यवस्थया न भवति, न सेत्स्यति, अपि तु कार्यकारणभावपुरस्सरेणैव कारणाभावे कार्याभावे पर्यवस्यति। एवञ्च नियमे पर्यवस्यति अस्माभिः दृष्टव्यम्। एदेव शास्त्रकारेण प्रातिस्विकरूपेण अनुभवसिद्धानां विषयाणां संग्रह सम्बन्धपुरस्सरं संग्रहणपूर्वकं शास्त्रकारेणोक्तं कारणाभावात् कार्याभाव इति। Sir, I have sent the Prashastapad Bhashyas with commentaries. Oh, okay. Thank you. एवं कार्यकारणभावः यदि लोके नाङ्गीक्रियेत तर्हि लोके व्यवस्था न स्यात्। लोके एतादृशी व्यवस्था कदा उपपद्यते? कारणे प्रवृत्तिः, कार्येच्छया कारणे प्रवृत्तिः लोके कदा उपपद्यते? यदा च कार्यकारणभावे भावः सिद्धः तदा तदानुगुण्येन लोके एतादृशी व्यवस्था दृश्यते इति वक्तुं शक्यते। अतएव कारणाभावात् कार्याभावः इति प्रथमं सूत्रं सूत्रकारेण सूत्रितम्। तदपि दृष्टम् अस्माभिः, न तु कार्याभावात् कारणाभावः। वैपरीत्येन वक्तुं न शक्यते। तन्त्वभावे तन्त्वभावे पटाभावो न दृष्टः। नैव, तन्त्वभावे पटाभावो दृष्टः, परन्तु पटाभावे तन्त्वभावो न दृष्टः। पटस्य नाशानन्तरमपि तन्तवः दृश्यन्ते, अथवा पटोत्पत्तेः पूर्वमपि तन्तवः दृश्यन्ते। पटः यत्र नास्ति तत्रापि तन्तवो दृश्यन्ते। तस्मात् कार्याभावे पटाभावे तन्तभावः वक्तुं न शक्यते। परन्तु तन्तभावे पटाभावः निश्चितः। यत्र तन्तुर्नास्ति, यस्मिन् काले तन्तुर्नास्ति, यस्मिन् देशे तन्तुर्नास्ति, तत्र पटो न भवति। एवञ्च कारणाभावे कार्याभावो दृष्टः, न तु कार्याभावात् कारणाभावः। एवञ्च कार्यकारणयोः अविशेषः वक्तुं न शक्यते। यदि कार्यकारणभावयोः अविशेषः स्यात् तर्हि कारणाभावे कार्याभावः, कार्याभावे कारणाभावः इति स्यात्। अविशेषो नाम अभेदः। यदि कार्यकारणयोः अभेदः सांख्यवत् स्वीकृतः स्यात् तर्हि कारणाभावे कार्याभावः यथा दृष्टः तथा कारणाभावे कार्याभावेपि कारणाभावः दृष्टः स्यात्। तन्तभावे यथा पटाभावः तथा पटाभावेपि तन्तभावः स्यात्। परन्तु तथा नास्ति लोके। बीजाभावे अंकुराभावः अनुभवसिद्धः, परन्तु अंकुराभावे बीजाभावः नास्ति। अंकुरस्य अभावेपि कोशादौ बीजानि दृश्यन्ते, तत्र अंकुरं नास्ति। एवञ्च बीजाङ्कुरयोः वस्तुतस्तु अविशेषः नास्ति, तयोः अभेदो नास्ति, अपि तु भेदेव अङ्गीकर्तव्यः। एवञ्च परिणामवादिभिः यादृशः कार्यकारणभावः स्वीकृतः तादृशकार्यकारणभावं स्वीकृत्य अस्माभिः नियमः वक्तुं न शक्यते। अपि तु अस्माभिः भेदं पुरस्कृत्यैव कार्यं कारणं चेति भिन्नम् इति भेदं पुरस्कृत्यैव एतादृशी व्यवस्था कल्पनीया।
एवञ्च प्रथमलक्षणसूत्रद्वये कार्यकारणव्यवस्था वैशेषिकाभिमता कार्यकारणव्यवस्था प्रथम उपस्थापिता। एवञ्च लोकप्रतीतिमाश्रित्य लोके यथा सामान्यानां प्रतीतिर्भवति तादृशप्रतीतिमाश्रित्य कार्यकारणव्यवस्था कार्यकारणयोः भेदव्यवस्थापि प्रथमं कार्यं कारणं चैव नाङ्गीकुर्वन्ति बौद्धाः ते निराकृताः। किमर्थं लोके एषा व्यवस्था दृश्यते तदभावे तदभावः अन्यथा सम्बन्धे यदि न स्यात् तर्हि तादृशसम्बन्धे यदि न स्यात् तर्हि बीजाभावे अङ्कुराभावः कथं व्यवस्थाप्येत। तर्हि बीजाभावे अङ्कुराभावः इति व्यवस्था लोके एतदर्थं दृश्यते तयोर्मध्ये कार्यकारणभावरूपसम्बन्धः अस्ति इत्यतः। एवञ्च तयोः अभेदः किमर्थं न स्वीकृतम् अविशेषः किमर्थं न स्वीक्रियताम् इति चेत् यथा कारणाभावात् कार्याभावो दृष्टः तथा कार्याभावादपि कारणाभावः दृश्येत तयोः अविशेषश्चेत्। अतः तयोः अविशेषः वक्तुं न शक्यते विशेषे वक्तव्यः भेद एव वक्तव्यः कार्यं कारणं चेत् भिन्नम् इति व्यवस्था वैशेषिकी कार्यकारणभाव व्यवस्था अत्र प्रथमसूत्रद्वयेन व्यवस्थापिता। अत्र अहं किञ्चिदिव यत् यत् तद्वयं प्रेषितं तदहं किञ्चित् पश्यामि। एका न्यायकन्दली अपला किरणावलिका एवम् कृपया तत्र मया ईमेल शेरिंग रिक्वेस्ट प्रेषितं तत् प्रेषितम्। अत्र न्यायकन्दली प्रेषिता सम्यक् अस्ति। So I have sent Nyay Kandli and Kiranavali. Yes. परन्तु भाष्यं
तत्र भाष्यपठनाय अनुकूलं न भवति. Sir, the Nyayakandli has Prashastapad Bhashya at the top, and thereafter they write Nyayakandli, so it should be available there. Yeah, due to the length of the text of Nyayakandli text, the finding of the appropriate portion of Prashastapada Bhashya will be little difficult. But anyway, it's readable and it's very good. Okay, I will use it. So this is very good text because of its vastness, and also a lot of textual criticism is also included in the edition. Okay, I'll do this. Thank you. So now, वयं प्रकृतम् अनुसरामः. तदनन्तरं न तु कार्यात् एतत् सूत्रद्वयं मया व्याख्यातं. सामान्यं विशेष इति बुद्ध्यपेक्षम् इति तृतीयं सूत्रम्. अयमस्ति विशेषः. कार्यकारणयोः यद्यपि कार्यं कारणं चेति सम्बन्धेव नापेक्षितः इति प्रथमं मतं निराकृतं. कार्यकारणभावः अपेक्षितः इति प्रथमम् उपस्थापितं. तदनन्तरम् उक्तं कार्यकारणयोः अभेद एव स्वीक्रियताम्, अविशेष स्वीक्रियताम्, तर्हि कार्यं कारणमिति पृथक् नास्ति इति तदपि निराकृतं. कार्याभावात् कारणाभावो न दृष्टः, तस्मात् कार्याभावेपि कारणसत्त्वं दृश्यते, तस्मात् तयोः अविशेषः वक्तुं न शक्यते इति उक्तम्. इदानीम् अन्यं किञ्चिन् मतं कार्यकारणयोः सामान्यविशेषभावः. सामान्यविशेषभावः इत्यनेन किमुच्यते? कारणं सामान्यं, कार्यं विशेषः. अतएव कारणजन्यं कार्यम् इति नास्ति, अपितु कारणं सामान्यं, कार्यं विशेषः. कदाचित् सामान्यरूपस्य दर्शनेपि विशेषरूपस्य दर्शनं न भवति, परन्तु विशेषः अस्ति चेत् सामान्यं भवत्येव. यथा उदाहरणं पश्यन्तु, सामान्यविशेषभावः कुत्र अस्ति? वृक्ष आम्रवृक्षयोः सामान्यविशेषभावः अस्ति. वृक्षः अस्ति चेत् आम्रवृक्षः अस्ति इति नास्ति नियमः, अपितु आम्रवृक्षः अस्ति चेत् वृक्षः भवत्येव. एवञ्च वृक्षत्वं सामान्यम्, आम्रत्वं विशेषः. एवं सामान्यविशेषभावं पुरस्कृत्य एव कार्यकारणभावव्यवस्थापि निरूपयितुं शक्यते. यत्र यत्र पटः दृष्टः तत्र सर्वत्रापि तन्तुः अपि अस्ति, परन्तु तन्तुमात्रसिद्धौ पटसिद्धिर्नास्ति. एवञ्च तन्तुमात्रसिद्धि, तन्तुमात्रं सामान्यं,
पटः विशेषः तन्तुपटयोः सामान्यविशेषभावमेव स्वीकृत्य व्यवस्था कल्पयितुं शक्यते किमर्थं कार्यकारणभावव्यवस्था इति अन्यन्मतं किञ्चिदस्ति एवञ्च एवं रूपेण विवदताम् उत्तरं दातुम् अत्र सूत्रं प्रवर्तते सामान्यं विशेष इति बुद्ध्यपेक्षम् सामान्यं विशेषः इति यदस्ति तद् बुद्ध्यपेक्षं भवति बुद्ध्यपेक्षा व्यवस्था वस्तुस्तु यत्र कार्यकारणभाव व्यवस्था अस्ति तत्र बुद्ध्यपेक्षा व्यवस्था नास्ति तत्र कार्यकारणभाव व्यवस्था अस्ति अनयोः भेदः अस्ति सामान्य विशेषभावः केवलं बुद्धिपरिकल्पिता व्यवस्था कश्चित् पश्यति न पश्यति इत्यनेन कस्यचित् बुद्धिमपेक्ष्य तन्तोः पटस्य वा व्यवस्था नास्ति कस्यचित् बुद्धिमपेक्ष्य तन्तुः पटं न जनयति अथवा तन्तुः पटरूपेण न दृश्यते अथवा पटाभावेपि तन्तुमात्रं तिष्ठति कारणमूलक पश्यन्तु सर्वदैव अन्यः पश्यति इति न पश्यति वा तन्तुः कारणबलात् पटरूपं प्राप्नोति यदा च तन्तुः संयोग संबंधं प्राप्नोति अर्थात तन्तौ यदा च क्रियाः उत्पद्यन्ते क्रियाद्वारा तन्तुषु संबंधो जायते आतान वितान संयोग रूप संबंधो जायते तदानीं कस्यचित् बुद्धिम् अनपेक्षैव तन्तुः पटः जायते सामान्यं विशेष इति तु बुद्ध्यपेक्षम् प्रकृतं तु कार्यकारणभाव व्यवस्था तो बुद्ध्यपेक्षा न भवति एषा वास्तविकी व्यवस्था वर्तते एवं च बुद्ध्यपेक्ष व्यवस्था नास्ति अपि तु वास्तविकी काचित् व्यवस्था वर्तते अद्य वयं भेदः दर्शितः सूत्रकारेण कार्यकारणभाव व्यवस्था वास्तविकी सामान्य विशेष व्यवस्था बुद्ध्यपेक्षा उपस्कार सूत्र भाष्यकारेण अत्र एवं उपोद्घातः प्रदत्तः पदार्थत्रयोद्देश लक्षणानन्तरम् इदानीम् उद्दिष्टस्य सामान्य पदार्थस्य लक्षणमाह पूर्वं सामान्य व्यवस्था पूर्वमुक्ता एवञ्च अनुवृत्त बुद्धिं जनयति सामान्यं व्यावृत्त बुद्धिं जनयति विशेषः एवञ्च पदार्थ पूर्वं पदार्थाः ये उक्ताः तेषाम् उद्देशः नामकरणं कृतं तदनन्तरं लक्षणं निरूपितम् इदानीं प्रसङ्गः आयातः लक्षणकरण निरूपणावसरे सामान्य लक्षणं विशेष लक्षणम् इत्युक्तम् किमर्थं सामान्य लक्षणम् इत्युक्तं विशेष लक्षणं व्यावृत्तिं जनयति इतरस्माद् व्यावर्तयति तच्च सामान्य लक्षणं विशेष लक्षणं व्यावर्तयति सामान्य लक्षणम् अनुवर्तयति अर्थात् अनुवृत्ति बुद्धिं जनयति अनुगत बुद्धिं जनयति इति सामान्यम् इति पूर्वम् उक्तम् तदर्थमेव अत्र सामान्यं नाम किं विशेषो नाम कः इति निरूपणाय इदं प्रवृत्तम् इति सूत्रकारः कथयति तत्रापि बुद्ध्यपेक्षम् इत्यस्य कोऽर्थः इत्यत्र विवरणमपि ददाति परन्तु मया यदा सूत्राणि इमानि पठितानि तत्र कश्चन एवं रूपेण सम्बन्ध केवलं पूर्वं पदार्थोद्देशकरणकाले सामान्यमिति प्रयुक्तं तस्य अर्थविवरणं न कृतम् इदानीं क्रियमाणं भवति इति प्रसङ्गात् संगतिं सम्पाद्य अथवा अवसरसंगतिं वा सम्पाद्य सूत्रावतरणं मम बहु इष्टं नाभवत् अत्र वस्तुतः संगतिरस्ति कीदृशी संगतिरस्ति इति चेत्
अत्र कीदृशी संगतिरस्ति इत्युक्ते कार्यकारणभावव्यवस्था भिन्ना, सामान्य विशेष भाव व्यवस्थयैव कार्यकारणभावव्यवस्थापि निर्वोढुं शक्यते इति यत् मतं तन्मतं न युक्तं, तन्मतं नेष्यते इति शास्त्रकारस्य अभिप्रायः। अतएव सामान्य विशेष व्यवस्था एव ये कार्यकारणभावमपि निर्वोढुं प्रयतन्ते तेषां कृते उत्तररूपेण इदं सूत्रं प्रवर्तते इति व्याख्यानं समुचितमिति मे भाति। बुद्ध्यपेक्षम् इत्यस्य कोऽर्थः? बुद्धिमपेक्ष्य प्रवर्तते, बुद्धिन्नापेक्ष्य प्रवर्तते इत्यस्य कोऽर्थः? तत्र मया पूर्वमपि बहु विचिन्तितं। किञ्चित् अस्माभिः अत्र सर्वत्रापि पारम्परिक शास्त्ररीत्यापि अत्र विचारः करणीयः। इतोपि अन्यत्रापि मया किरणावली ग्रन्थ इत्यादि ग्रन्थेषु किमुच्यते इत्यपि पुनरेकवारम् आकलनं कुर्मः। परन्तु एतान् प्रश्नान् मनसि स्थापयामः। संख्यादिकं बुद्ध्यपेक्षं भवति, परन्तु बुद्ध्यनपेक्षसंख्यादिकमपि स्वीक्रियते वैशेषिकैः। किमर्थम् इति मया गतपर्याये प्रतिपादितं। यदा संख्याम् अनवलम्ब्यैव कार्याणि जायन्ते तदानीं वक्तुं शक्यते बुद्ध्यपेक्षमिति। परन्तु संख्याम् अवलम्ब्य कानिचित् कार्याणि उत्पद्यन्ते। यत्र द्वयोः परमाणुवोः संयोगेनैव दणुकम् उत्पद्यते, तर्हि द्वित्वमपि तत्र भौतिक व्यवस्थया कार्यकारणव्यवस्था द्वित्वमपि कारणं भवति। तद्द्वित्वं केवलं बुद्ध्यपेक्षं चेत्, अपेक्षा बुद्धिजन्यं चेत्, तर्हि तस्य कथं भूतोत्पत्तौ, दणुकरूपभूतोत्पत्तौ तस्य कारणत्वं कथम् इति न ज्ञायते। अतएव द्वित्वं वस्तुतः जायते, द्वित्वं वस्तुतः विद्यते। समवायसम्बन्धेन द्वित्वरूपसंख्या परमाणु विद्यते इति स्वीकरणेनैव तादृशद्वित्वसंख्यायाः तत्र कारणत्वमपि वक्तुं शक्यते। अतएव एतादृशी व्यवस्था काचित् कल्पिता। अत्र प्रकृतं सामान्यं विशेषः इति बुद्ध्यपेक्षम् इति कथनेन कार्यकारणभावः बुद्ध्यपेक्षो न भवति इति सूचितं। सामान्यविशेषभावः बुद्ध्यपेक्षः इति सूचितम्। सामान्यस्य च विशेषस्य च लक्षणं बुद्धिरेव। बुद्ध्यपेक्षमिति द्वयमपि स्वीकृत्य, सामान्यं विशेषः इति द्वयमपि स्वीकृत्य इति द्वयं बुद्ध्यपेक्षम् इत्यर्थः। बुद्धिः अपेक्षा लिंगं लक्षणं वा यस्य तद्बुद्ध्यपेक्षम् इति व्याख्यानं कृतम्। बुद्धिः अपेक्षा, अपेक्षा इत्युक्ते लिंगं लक्षणं वा। तत्र नित्यम् अनेक व्यक्ति वृत्ति सामान्यं, नित्यत्व सति स्वाश्रय अन्योन्याभाव समानाधिकरणं वा। परमपि सामान्यम् अपरमपि तथा, परन्तु सामान्यं विशेषसंज्ञामपि लभते। यथा द्रव्यमिदं द्रव्यमिदम् इत्यनुवृत्त प्रत्यये सत्येव नायं गुणः नेदं कर्मेति विशेष प्रत्ययः, तथा च द्वित्वादीनां सामान्यानामेव विशेषत्वम्। पश्यन्तु, तर्हि एकस्यैव धर्मस्य सामान्यत्वमपि अस्ति, विशेषत्वमपि अस्ति। तस्य अर्थः कः? एक एव धर्मः यः सामान्यम् इति स्वीक्रियते, द्रव्यत्वं, द्रव्येषु सामान्यं, समानानां भावः धर्मः सामान्यं, द्रव्येषु सर्वेषु विद्यमानम् एकं द्रव्यत्वं, द्रव्याणां सामान्यं। परन्तु तदेव द्रव्यत्वं विशेषः व्यावृत्तिबुद्धिं जनयति। कथं? नायं गुणः नायं कर्म इत्येवं रूपेण द्रव्येषु व्यावृत्तिबुद्धिं जनयति इत्यतः द्रव्यत्वमेव विशेषः अपि भवति। एवञ्च द्रव्यत्वं सामान्यमपि भवति, विशेषोऽपि भवति इति व्यवस्था बुद्ध्यपेक्षा। एतत् नियतरूपेण एकः धर्मः सामान्यमपि भवति विशेषोऽपि भवति इति कथम्
इति चेत् तद् बुद्ध्यपेक्षत्वात्। ननु विधिरूपं सामान्यं नास्त्येव अनुगतमतेः तद् अतद्व्यावृत्तेवोपत्तेः तत्सर्वम् अहं न पश्यामि। तत्र पूर्वमपि एषः विषयः तत्र आगतः। भावः अनुवृत्तेरेव हेतुत्वात् सामान्यमेव। तत्र भावो नाम सत्ता। मया उक्तं भावो नाम सत्ता इति कथं भवति? भवति भवति इति प्रतीतिः केषुचिदेव सामान्य लौकिकी प्रतीतिः केषुचिदेव भवति। द्रव्यमस्ति, गुणः अस्ति, कर्म अस्ति। सामान्यादिषु भवति इति प्रतीतिः न भवति। सत्तारूपः भावः केवलं त्रिषु अस्ति। तद् अनुवृत्तिरपि अनुवृत्तत्वेन दृश्यते। तस्मात् अनुवृत्तेरेव हेतुत्वात्। किमर्थम् अनुवृत्तेः हेतुत्वात्? द्रव्ये गुणे कर्मणि च अनुवृत्तबुद्धिर्भवति। इदं सत् इदं सत् इदं सत् इति सत्तावत् इति कृत्वा सर्वत्रापि अनुवृत्तबुद्धिर्भवति। कस्यापि व्यावृत्तिर्नास्ति। कस्यापि तत्र व्यावृत्तिर्नास्ति। अतएव अनुवृत्तिबुद्धिहेतुत्वात् व्यावृत्तेरभावात् अनुवृत्तेरेव हेतुत्वात् इत्यनेन व्यावृत्तेरभावात् इत्यर्थः। व्यावृत्तिबुद्धेरभावात् सामान्यमेव। सत्ता सामान्यमेव इत्यनेन परमेव। केवलं परत्वं तस्य पराजातिः। इतराणि च सामान्यानि। द्रव्यत्वं, गुणत्वं, कर्मत्वं च सामान्यानि विशेषाश्च। एते त्रयः द्रव्यत्वं, गुणत्वं, कर्मत्वं च यानि सामान्यानि सन्ति, एते सामान्यधर्माः विशेषाश्च भवन्ति। सामान्यानि भवन्ति, विशेषाश्च भवन्ति। उभयं तत्र उभयविधत्वं तत्र वर्तते इति सोदाहरणं दर्शितम्। परन्तु यः विशेषेव स्वीकृतः इति चेत् अन्यत्र अन्तेभ्यः विशेषेभ्यः सामान्यं तावत्पर्यन्तं विशेषः भवति। विशेषपर्यन्तं विशेषः यः वर्तते सः विशेषमात्रं, स तु सामान्यं न भवति। एवञ्च मध्यगतानि यानि सामान्यानि सन्ति, परसामान्यं परित्यज्य सत्तां परित्यज्य मध्यगतानि यानि सामान्यानि सन्ति, तानि सामान्यानि विशेषाश्च भवन्ति। अन्यत्र विशेष अन्तेभ्यः विशेष अन्त्यवृत्तयः याः ये विशेषाः परमाणुगताः विशेषाः ते तावत् विशेषमात्रं भवन्ति। अन्ये सर्वे सामान्यानि विशेषाश्च भवन्ति। तान् परित्यज्य इति किमर्थं? तेषां सामान्यरूपत्वं नास्ति। यतः ते व्यावृत्त्यर्थमेव स्थिताः। परमाणुषु अन्त्यद्रव्येषु व्यावृत्त्यर्थमेव ये पदार्थाः स्थिताः विशेषाः, ते कथं सामान्याः भवन्ति? यदि सामान्याः भवन्ति तर्हि तेषां विशेषत्वं गच्छति। यदि विशेषत्वं गच्छति तर्हि विशेषत्वं हीनं, तर्हि तेषां कार्यमेव न भवति। तेषां स्वरूपहानिर्भवति। अतएव स्वरूपहानिः इति जाति बाधकेषु संगृहीतं। स्वरूपहानिः इति स्वरूपहानिर्भवति इत्यतः तत्र तेषां सामान्यरूपत्वं, सामान्यरूपाणां विशेषरूपत्वं न विशेषरूपत्वमेव स्वीकृतं, सामान्यरूपत्वं न स्वीकृतम्।
एवञ्च एतावत्पर्यन्तम् अनेन प्रबन्धेन किम् उक्तं, सामान्यं विशेष इति व्यवस्था काचित् अस्ति, तस्यां व्यवस्थायां सामान्यानि परसामान्यं परित्यज्य सामान्यानि सर्वाण्यपि विशेषाः भवन्ति, विशेषाश्च सामान्यानि भवन्ति। अन्त्यद्रव्येषु विद्यमानाः विशेषाः ये व्यावृत्त्यर्थमेव स्वीकृताः ते तावत् सामान्यरूपत्वं न भजन्ति। मध्ये सामान्य विशेष व्यवस्था या वर्तते सा व्यवस्था बुद्ध्यपेक्षा अस्ति, बुद्धिलक्षणा वर्तते, बुद्धि कृता वर्तते। एकया रीत्या बुद्धि कृता इत्यपेक्षया बुद्धि बुद्धि बुद्धिः लक्षणम् अथवा बुद्धि लिंगम, तत्र बुद्धि तत्र लिंगम, लिंग बुद्धि ज्ञापितं, बुद्ध्या ज्ञापिता काचित् व्यवस्था तत्र वर्तते इति एवं रूपेण अस्माभिः व्यवस्था स्वीकरणे सूत्राणां इयं व्याख्या अस्माभिः एवं रूपेण द्रष्टुं शक्यते। अत्र वस्तुतः तर्कसङ्ग्रहमारभ्य वैशेषिकव्यवस्था अस्माभिः अन्यत्र अन्यत्र इतरेषु ग्रन्थेषु च अधीता वर्तते, परन्तु सूत्रेषु मूलसूत्रेषु एवं रूपेण यत् चिन्तनं प्रवर्तते, येन क्रमेण चिन्तनमस्ति तत् क्रमेण अस्माभिः चिन्तनम् अध्येतव्यं, तेन अस्माकं बुद्धिवैशद्यं भवति, स्पष्टता च भवति, इतरेषु ग्रन्थेषु प्रतिपादितानां विषयाणां स्फुटतरं ज्ञानं भवति इति मे विश्वासः। अस्तु, एतावता अद्यतनव्याख्यानं समापयिष्यामि। अत्र केऽपि प्रश्नाः सन्ति चेत् पृच्छन्तु। अग्रिम चक्रे वैशेषिकभाष्यं यत् धवल पटल महोदयेन प्रेषितं तद् भागं स्वीकृत्य पुनः अग्रे सूत्राणि पठामः। नमो नमः, धन्यवादः। अस्तु सर, धन्यवादाः सर।